लङ्लकारः भवति। इत्थञ्च प्रेरणादौ लिङ्लकारः भवति। भूतकालसामान्ये लुङ्लकारः भवति। एवमेव क्रियायाः अनिष्पत्तौ सत्यां भूतार्थे भविष्यदर्थे च लृङ्लकारः भवति। इति संक्षेपेण सर्वेषामपि ङिल्लकाराणाम् अर्थाः ग्रन्थकारेण उक्ताः। तत्र अनद्यतने लङ् इति सूत्रेण लङ्लकारः विधीयते। ततश्च अनद्यतने भूते अनद्यतने अनद्यतने भूते अर्थे लङ्लकारस्य प्रयोगः क्रियते। कथमिति चेत् तत्र उदाहरणं दीयते, अस्य पुत्रः अभवत् इति तस्य उदाहरणम्। इत्थञ्च अनद्यतनभूते अर्थे लङ्लकारः भवति। तदनन्तरं लिङ्लकारस्य अर्थः ग्रन्थकारेण विव्रियते। तत्र लिङ्लकारविधायकं पाणिनीयं सूत्रं वर्तते, विधिनिमन्त्रण आमन्त्रण अधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् इति सूत्रेण लिङ्लकारः विधीयते। विद्यादिषु अर्थेषु लिङ्लकारः स्यात् इति तस्य अर्थः। तत्र सर्वेषामपि पदानाम् अर्थाः अस्माभिः दृष्टाः। विधिः नाम प्रेरणं, निमन्त्रणं नाम नियोगकरणम्, आमन्त्रणं नाम आदरपूर्वकम् आह्वानम्, अधीष्टः नाम सत्कारपूर्वकः व्यापारः, सम्प्रश्नः नाम इदं कर्म कर्तव्यं वा न वा इति विचार्य निर्धारणं, पुनः प्रार्थना नाम याञ्च इति सर्वेषामपि शब्दानाम् अर्थाः दृष्टाः। तदुपरि तत्र सन्देहः क्रियते, ननु यद्यपि विधिनिमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् इत्यत्र विधिः निमन्त्रणम् आमन्त्रणम् अधीष्टः इति चत्वारः ये अर्थाः उक्ताः, चतुर्षु अपि अर्थेषु सामान्यतया सामान्यः धर्मः कश्चन अवलोक्यते। सः धर्मः कः इति चेत् प्रवृत्तिरूपः प्रवर्तनारूपः धर्मः चतुर्षु अपि अर्थेषु सामान्यतया अवलोक्यते। ततश्च विधि निमन्त्रण आमन्त्रण अधीष्ट इति चतुर्णां पदानां स्थाने केवलं प्रवर्तना शब्द एव वक्तुं शक्यते। ततश्च प्रवर्तना संप्रश्न प्रार्थनेषु लिङ् इत्येव सूत्रन्यासः भगवता पाणिनिना कर्तुं शक्यते स्म। परन्तु पाणिनिना तथा नोच्यते। विविच्य उच्यते, विधिः निमन्त्रणम् आमन्त्रणम् अधीष्टः इति विविच्य कथ्यते। किं तस्य प्रयोजनम्? अस्ति प्रवर्तनारूपम् अनुस्यूतं चतुर्ष्वपि। तत्रैव लिङ् विधातव्यः। किं भेदस्य विवक्षया? भेदेन उपादानं कुतः इति तत्र प्रश्नः क्रियते। तस्य समाधानं कथ्यते, न्यायव्युत्पादनार्थं वा प्रपञ्चार्थमथापि वा विशेषधर्मव्यापकः सामान्यः धर्मः। अर्थात विशेषधर्मस्य ज्ञान अनन्तरं सामान्यधर्मः ज्ञायते इति न्यायं स्मारयितुं अथवा प्रपञ्चार्थं स्पष्टप्रतिपत्त्यर्थं सर्वेषामपि अर्थानां पृथक् पृथक् निर्देशः कृतः। तावदेव तस्य प्रयोजनम्। यद्यपि प्रवर्तना संप्रश्न प्रार्थनेषु लिङ् इत्येव वक्तुं शक्यते स्म, अथापि सर्वेषामपि स्पष्टरूपेण बोधः यथा स्यात् इत्येतदर्थं पृथक् पृथक् अर्थनिर्देशः कृतः। अन्यथा प्रवर्तना संप्रश्न प्रार्थनेषु लिङ् इति सूत्रन्यासेऽपि इष्टार्थः सिद्ध्यत्येव। इत्थञ्च विद्यादिषु अर्थेषु लिङ्लकारः भवति। तत्र विधिः नाम प्रेरणम्, अतः प्रेरणारूपे च प्रेरणादौ इति कारिकायां कथितं। ह्यो भूते प्रेरणादौ च इत्यत्र प्रेरणा इति शब्दः कथितः। प्रेरणा नाम विधिः प्रवर्तनात्वम्, अतः प्रवर्तनात्वम् इत्येव लिङ्लकारस्य अर्थः, मुख्यः अर्थः इति एतावत्पर्यन्तं साधितः। इतः परं प्रवर्तना प्रवृत्तिः, कार्ये प्रवृत्तिः इति कथ्यते। प्रवर्तनात्वस्य किं लक्षणम् इति विचारः ग्रन्थकारेण क्रियते। प्रवर्तनात्वं च किम्
इति चेत् प्रवृत्तिजनक ज्ञान विषयता अवच्छेदकत्वम् प्रवृत्तिजनक ज्ञान विषयता अवच्छेदकत्वम् एकवारं तत्र दर्शयामि तत्र वैयाकरणमतरीत्या प्रवर्तनात्वस्य किं लक्षणम् इति विचारः ग्रन्थकारेण क्रियते प्रवर्तनात्वं नाम किम् इति चेत् ग्रन्थकारः कथयति प्रवृत्तिजनक ज्ञानविषयता अवच्छेदकत्वं प्रवृत्तिजनक ज्ञानविषयता अवच्छेदकत्वं प्रवर्तनात्वम् अर्थात् प्रकृतलक्षणस्य अर्थः कः इति चेत् प्रवृत्तिजनकं तन्नाम कार्ये प्रवृत्तिः भवति इदानीं यत्किमपि वयं कार्यं कुर्मः तस्मिन् कार्ये अस्माकं प्रवृत्तिः भवति कार्यप्रवृत्तेः जनकं यत् ज्ञानं तत्र कार्यप्रवृत्तेः पूर्वं किञ्चित् ज्ञानम् अस्माकं मनसि जायते यदि ज्ञानं जायते चेदेव वयं तस्मिन् कार्ये अथवा तस्मिन् कर्मणि वयं प्रवृत्ताः भवेम तर्हि कार्ये प्रवृत्तौ किं ज्ञानं जायते अस्माकम् इति चेत् तत्र किञ्चित् विशिष्टं ज्ञानं जायते किं तत् इदं मदिष्ट साधनम् इति ज्ञानं सर्वेष्वपि कार्येषु प्रवृत्तौ जायते इदं मया इतः परं यत् कार्यं क्रियते तच्च कार्यं मम इष्टं जनयति किमपि मम किमपि लक्ष्यमस्ति अतः कञ्चित् लक्ष्यं मनसि निधाय अहम् अस्मिन् कार्ये संवृत्तः इदानीं प्रवृत्तः अस्मि अतः एतेन कार्येण मम किञ्चित् इष्टं सिद्ध्यति इदं कार्यं मम इष्टं जनयति इदं मदिष्टसाधनम् इति ज्ञानं सर्वत्रापि कार्ये भवत्येव कार्यप्रवृत्तिजनकं यत् ज्ञानं वयं यस्मिन् कस्मिन्नपि कार्ये अथवा कर्मणि यदि प्रवृत्ताः तर्हि ततः पूर्वम् अस्माकं किञ्चित् ज्ञानं जायते तच्च ज्ञानम् इदं मदिष्टसाधनम् अभिलषितः यः अर्थः अस्ति तस्य जनकम् इदं कार्यम् इत्थञ्च एतादृशज्ञाने जाते एव अस्माभिः तस्मिन् कर्मणि तत्र किं तत् कार्यं कर्तुं वयं गच्छामः वयं तत्र कार्यं कर्तुं प्रयत्नं कुर्मः अतः सर्वस्यापि कार्यस्य किञ्चित् जनकं ज्ञानं भवति इदं मदिष्टसाधनम् इति ज्ञानम् इष्टसाधनता ज्ञानमेव सर्वत्र मनुजस्य कार्येषु प्रवृत्तिं जनयति यदि इदं कार्यं मम इष्टार्थं नैव साधयति तर्हि वयं तत् कार्यं कर्तुमेव न गच्छामः कार्याणि तु बहूनि भवन्ति लोके परन्तु अस्माभिः कुत्र गम्यते इदानीं पाठः क्रियते तेन अस्माकं ज्ञानस्य अभिवर्धनं भवति इत्यतः मया पाठ्यते युष्माभिः पठ्यते परीक्षार्थं परीक्षा इति एकः लाभः परीक्षायाम् अङ्काः समीचीनाः मिलन्ति पुनः तत्र सर्टिफिकेट् मिलति इति एकः लाभः किञ्च ज्ञानवर्धनम् इति अपरः लाभः भोजनं कुर्मः कुतः कुर्मः बुभुक्षायाः निवारणार्थम् अतः बुभुक्षा निवारणमेव भोजनकर्मणः प्रयोजनं भवति इत्थञ्च यत्किमपि कार्यं भवन्तः कुर्वन्तु तत्र सर्वत्रापि इष्टार्थलाभः भवत्येव इष्टार्थलाभं मनसि निधायैव अस्माभिः कर्म क्रियते इत्थञ्च कार्यप्रवृत्तिजनकं यत् ज्ञानम् इदं मदिष्टसाधनम् इति ज्ञानम् तादृशज्ञाने यः विषयः इदं मदिष्टसाधनम् इति ज्ञानमस्ति तत्र विषयः कः सर्वत्रापि इदानीं ज्ञाने कश्चन विषयः भवत्येव
विषयं विना ज्ञानस्य उपस्थितिः नास्त्येव। मम किञ्चित् ज्ञानं जातं, परन्तु किं कृतं ज्ञानम् इति अहं न जानामि इति तु वक्तुं न शक्यते एव। यत्किमपि विषयं स्वीकृत्यैव ज्ञानं भवति। विषयः ज्ञानम् इत्यनयोः सपरेट् कर्तुं नैव शक्यते एव। अतः ज्ञानं चेत् तत्र कः विषयः इति अस्माभिः द्रष्टव्य एव। प्रकृते इदं मदिष्टसाधनम् इति ज्ञानं जातं, तत्र विषयः कः? इष्टसाधनमेव विषयः भवति। तस्य ज्ञानस्य यः विषयः इष्टसाधनम्, तस्मिन् विषये इष्टसाधनरूपे विषये विद्यमानः धर्मः। तत्र कः धर्मः अस्ति? इष्टसाधने इष्टसाधनत्वम् इति धर्मः अस्ति। अतः इष्टसाधनत्वमेव प्रवर्तनात्वम्। इष्टसाधनत्वम् इस् इक्वल् टु प्रवर्तनात्वम्। तदेव कथे प्रवृत्तिजनक ज्ञान विषयता अवच्छेदकत्वम्। तत्र अवच्छेदकरूपेण यः धर्मः वर्तते, अर्थात् तस्मिन् इष्टसाधने विद्यमानः धर्मः इष्टसाधनत्वरूपधर्मः, तदेव प्रवर्तनात्व शब्देन कथ्यते। इत्थञ्च प्रवृत्तिजनक ज्ञान विषयता अवच्छेदकत्वं प्रवर्तनात्वं, तन्नाम कः अर्थः? इष्टसाधनत्वम् इस् इक्वल् टु प्रवर्तनात्वम्। इष्टसाधनत्वं नाम किम्? अभीप्सित अर्थलाभः। इदं मदिष्टसाधनम्, इदं कार्यं मम इष्टं जनयति इति यत् ज्ञानम् अस्ति, तत्र यः विषयः अस्ति, तस्मिन् विषये यः धर्मः अस्ति, स एव इष्टसाधनत्वधर्मः। इष्टसाधनत्वमेव प्रवर्तनात्वम्। इत्थञ्च प्रवर्तनात्वरूपे अर्थे लिङ्लकारः भवति इत्यर्थः सिद्ध्यति। लक्षणस्य समन्वयः ज्ञायते वा? प्रवृत्तिजनक ज्ञान विषयता अवच्छेदकत्वं, तदेव ग्रन्थकारः कथयति। प्रवर्तनात्वं च प्रवृत्तिजनक ज्ञान विषयता अवच्छेदकत्वं, तच्च इष्टसाधनत्वस्य अस्ति इति तदेव विध्यर्थः। विध्यर्थः नाम लिङ्लकारस्य अर्थः। इत्थञ्च विष्टसाधनत्वमेव प्रवर्तनात्वम् इति वैयाकरणानाम् अभिप्रायः। इष्टसाधनत्वं नाम किम् इति चेत् इदं कार्यं मम इष्टं जनयति, अभीप्सितम् अर्थं सम्पादयति इदं कार्यम् इति ज्ञानमेव इष्टसाधनत्वज्ञानम्। तत्र यः विषयः अस्ति, तस्मिन् विषये यः धर्मः अस्ति, स एव धर्मः प्रवर्तनात्वशब्देन कथ्यते। अतः तादृशप्रवर्तनात्वे लिङ्लकारः विधीयते इति पक्षः वैयाकरणानां मते। वैयाकरणाः इत्थं स्वीकुर्वन्ति। इष्टसाधनत्वमेव प्रवर्तनात्वं, प्रवर्तनाय लिङ्लकारः भवति इति वैयाकरणानां मतरीत्या प्रवर्तनात्वस्य लक्षणम्। इतः परम् अन्ये दार्शनिकाः आगमिष्यन्ति। मीमांसकाः नैयायिकाः आगच्छन्ति। आगत्य किं कथयन्ति? इदं लक्षणं तैः स्वीक्रियते वा अथवा निराक्रियते वा अथवा किमपि अन्यद् योज्यते वा इति पुनः अस्माभिः द्रष्टव्यम्। अत्र सन्देहाः सन्ति वा? महोदय, अप्राप्य इच्छा एव लिङ्लकारः वा? किं किं किम्? अत्र अप्राप्य इच्छा। अप्राप्य इच्छा नाम मेधावी भूयासम्, अहं भगवद्गीतां स्मर्यासम्, अत्र लिङ्लकार भवति। भगवद्गीतां मया स्मरणे सत्यं। तेन किं लाभः, किं लभ्यते? भविष्यत्काले लभ्यते एव। तत्र किं फलम् इति द्रष्टव्यम्। इदं मदिष्टसाधनं, किं फलम्, अनेन कर्मणा मया किं फलम् आसाद्यते इति द्रष्टव्यम्।
फलं किं लोकेऽपि उच्यते खलु फलम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते फलम् अनुद्दिश्य फलम् अनु फलम् किम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते यत्किमपि फलं विना मन्दः मूर्खः अपि किमपि कार्यं न करोति अतः सर्वत्रापि किं फलम् इति ज्ञात्वैव अस्माभिः सा क्रिया अथवा तत्कर्म क्रियते अतः तादृश इदम् अदिष्टसाधनम् इति यत् ज्ञानम् अस्ति तत्र यः धर्मः अस्ति स एव प्रवर्तना स एव लिङ्लकारस्य अर्थः धन्यवादाः। अस्तु इति वैयाकरणमतरीत्या तर्हि नैयायिकाः किं वदन्ति इति चेत् नैयायिकाः इष्टसाधनत्वं प्रवर्तनात्वम् इति अङ्गीकुर्वन्ति तेन सह इतोपि अंशद्वयमपि तैः योज्यते इष्टसाधनत्वं प्रवर्तनात्वम् इति वैयाकरणैः यत् लक्षणं प्रोक्तं तत् ते अङ्गीकुर्वन्ति परन्तु अनेन सह इष्टसाधनत्वम् इति अंशेन सह अन्यमपि अंशं ते योजयन्ति कमंशं योजयन्ति इति चेत् अत्र ग्रन्थकारः कथयति यद्यपि एतत् कृतिसाध्यत्वस्यापि अस्ति तद् ज्ञानमपि प्रवर्तकत्वात् तज्ज्ञानस्यापि प्रवर्तकत्वात् तथापि यागादौ सर्वत्र तल्लोकत एव लभ्यत इति अनन्यलभ्यत्वात् न तच्छक्यम् बलवदनिष्ट अननुबन्धित्व ज्ञानञ्च न हेतुः द्वेषाभावेन अन्यथा सिद्धत्वात् नैयायिकैः अत्र अंशद्वयं पुनः सेपरेट् स्वीक्रियते इष्टसाधनत्वं प्रवर्तनात्वम् इति सम्यक् अङ्गीक्रियते केवलम् इष्टसाधनत्वमेव कार्ये प्रवृत्तिं नैव जनयति किन्तु तत्र कृतिसाध्यत्वम् इति अंशः अपि योजनीयः तदेव अत्र कथितं कृतिसाध्यत्वम् अपि लिङः अर्थः इष्टसाधनत्वं प्लस् कृतिसाध्यत्वम् कृतिसाध्यत्वम् इति शब्दस्य अर्थः कः कृतिः नाम प्रयत्नः इत्यर्थः प्रयत्नः यदि प्रयत्नः क्रियते चेदेव खलु कार्यं कर्तुं शक्यते अतः कृतिः नाम प्रयत्नः कृतिसाध्यत्वं तन्नाम किम् इदं कार्यं मम प्रयत्नेन साध्यते इति ज्ञानमपि प्रवृत्तौ कारणम् अस्माकं कृते बहूनि कार्याणि कर्तव्यानि इति इच्छा भवति तया इच्छया सह अस्माकं प्रयत्नोऽपि अपेक्षितः खलु प्रयत्नं विना कीदृशं कार्यं वयं कर्तुं शक्नुमः प्रयत्नं विना किमपि कार्यं कर्तुं न शक्नुमः इदानीं ममापि आशा अस्ति तत्र गन्तव्यम् अत्र गन्तव्यम् अमेरिकादेशं गन्तव्यं हिमालयं गन्तव्यम् इत्येवं रीत्या ममापि इच्छा अस्ति परन्तु सम्प्रति एट ए टाइम अहं कर्तुं शक्नोमि वा इदानीं डैरेक्ट् अहं हिमालयं गन्तुं शक्नोमि वा नास्ति इदानीं मम अत्र पुत्रौ स्तः गृहम् अस्ति अतः अनुक्षणम् अहं विहाय गन्तुं न शक्नोमि अतः यत्किमपि कार्ये इदमपि ज्ञानं स्यात् इष्टसाधनत्वम् इति एकः अंशः तदस्तु नाम तेन सह कृतिसाध्यत्वम् इत्यपि ज्ञानं भवेत् इदं कर्म अहं कर्तुं शक्नोमि वा मम प्रयत्नसाध्यं वा न वा इति विचार्यैव अस्माभिः तस्मिन् कर्मणि प्रवृत्तिः क्रियते अतः कृतिसाध्यत्वम् अपि प्रवृत्तौ प्रयोजनम् इदं कार्यं मम प्रयत्नेन साध्यते इति ज्ञानमपि प्रवृत्तौ कारणं भवति अतः प्रवर्तनात्वं नाम केवलम् इष्टसाधनत्वमेव एकवारं
अस्तु इत्थं च केवलम् इष्टसाधनत्वमेव लिङ्गर्थः इति न किन्तु इष्टसाधनत्वं प्लस् कृतिसाध्यत्वं लिङ्गः अर्थः इति वक्तव्यम् तदेव अत्र कथितं केवलम् इष्टसाधनता ज्ञानमेव प्रवृत्तिजनकं न प्रवृत्तौ मनुजम् अथवा मानवं नैव जनयति केवलम् इष्टसाधनता ज्ञानमात्रेण पुरुषस्य प्रवृत्तिः कुत्रापि न जायते यदि केवलम् इष्टसाधनत्वमेव यदि लिङ्गर्थः तर्हि पुरुषस्य चन्द्रगमने सुमेरुशिखरानयने च प्रवृत्तिः स्यात् केवलम् इष्टसाधनता ज्ञानमेव प्रवृत्तौ कारणम् इति यदि स्वीक्रियते तर्हि सर्वेषामपि चन्द्रगमने प्रवृत्तिः स्यात् इदानीं प्रायः येषामपि न सम्भवति चन्द्रमण्डलं गन्तुं तत्र वयं तु न शक्नुमः यूयमपि न शक्नुवन्ति अतः सुमेरुशिखरस्य आनयनं यथा हनुमान् आनीतवान् तद्वत् अस्माभिः आनेतुं तु न शक्यते परन्तु इच्छा तु अस्ति मया तथा करणीयम् इति कस्यचित् इच्छा अस्ति इच्छा मात्रेण तत्र प्रवृत्तिः भवति वा नास्ति तेन सह अस्माभिः एतदपि चिन्तनीयम् इदं कर्म मम प्रयत्न साध्यं वा अथवा प्रयत्न असाध्यं वा यदि प्रयत्न साध्यं तर्हि अहं तत् कर्म करोमि यदि मम प्रयत्न असाध्यं तर्हि अहं तत् कर्म न करोमि इत्थञ्च मम प्रयत्न साध्यं वा न वा इति ज्ञानमपि प्रवृत्तौ कारणं भवति यदि एषः अंशः कार्यप्रवृत्तौ नैव स्वीक्रियते तर्हि सर्वेषामपि पुरुषाणां चन्द्रगमनेऽपि प्रवृत्तिः स्यात् सुमेरुशिखरस्य आनयनेऽपि सर्वेषामपि प्रवृत्तिः स्यात् यतोहि तत्र इदं मदिष्टसाधनम् इति ज्ञानं तु अस्त्येव सुमेरु इति शिखरे बहवः बहूनि सुवर्णनाणकानि सन्ति इति प्रतीतिः अस्ति सुवर्णं कस्य वा नैव अपेक्षते सर्वेपि सुवर्णनाणकानि इच्छन्त्येव अतः सर्वेपि तत्र गच्छेरन् परन्तु गन्तुं शक्यते वा न शक्यते अतः मम प्रयत्न साध्यं वा न वा इति ज्ञानमपि कार्यप्रवृत्तौ हेतुः अतः कृतिसाध्यत्वम् इत्यपि अंशः स्वीकर्तव्यः कृतिसाध्यत्वं प्लस् इष्टसाधनत्वं प्रवर्तनात्वम् इति वक्तव्यं परन्तु वैयाकरणैः तथा नोक्तम् वैयाकरणैः केवलम् एक एव अंशः उक्तः इष्टसाधनत्वं प्रवर्तनात्वम् इत्येव वैयाकरणैः उक्तं तस्मिन् लक्षणे किञ्चित् न्यूनता वर्तते काचित् न्यूनता वर्तते तस्याः परिहारार्थं तत्र कृतिसाध्यत्वम् इति अंशः अपि योजनीयः यदि कृतिसाध्यत्वम् इति अंशः अपि योज्यते तर्हि चन्द्रगमने सुमेरुशिखरानयने च प्रवृत्त्यभावः यदि कृतिसाध्यत्वम् इति अंशः अपि स्वीक्रियते तदानीं यस्य कस्यापि चन्द्रगमने प्रवृत्तिः न भवति सुमेरुशिखरस्य आनयनेपि प्रवृत्तिः न भवति यतोहि तत्र इष्टसाधनता ज्ञाने सत्यपि इदं कार्यं मम प्रयत्नसाध्यं न इति विज्ञातत्वात् परन्तु अहं तु कर्तुं न शक्नोमि चन्द्रमण्डलं गन्तुम् अहं न शक्नोमि सुमेरुशिखरस्य आनयनं कर्तुमपि अहं न शक्नोमि इति ज्ञानं तु सर्वेषामपि पुरुषाणां भवत्येव अतः अस्मिन् कर्मणि कृतिसाध्यत्वस्य अभावात् तस्मिन् कर्मणि प्रवृत्तिः न भवति अतः सर्वत्रापि प्रवृत्तौ कृतिसाध्यत्वम् अपेक्षितमेव तस्मात् इदं कार्यं मम प्रयत्न साध्यं वा न वेति ज्ञानमपि प्रवृत्तौ कारणम् अतः लिङर्थे कृतिसाध्यत्वम् इति अंशः अपि योजनीयः वैयाकरण उक्तलक्षणे तत्र न्यूनता अस्ति अतः तत्र कृतिसाध्यत्वम् इति अंशः अपि योजनीयः तदानीं किं भवति कृतिसाध्यत्वं प्लस इष्टसाधनत्वम् इज इक्वल टू
प्रवर्तनात्वं प्रवर्तनारूपे अर्थे लिङ्लकारः भवति इत्येवम् अर्थः सिद्ध्यति। अतः कृतिसाध्यत्वमिति अंशः अपि तस्मिन् लक्षणे योजनीयः इति वदन्ति नैयायिकाः। ज्ञायन्ते अत्र तु इष्टसाधनत्वम् इति शब्दस्य अर्थः सम्यक् ज्ञेयः, कृतिसाध्यत्वम् इति शब्दस्य अर्थः सम्यक् ज्ञेयः। पुनः अपरः अपि आगमिष्यति। अत्र ज्ञायते वा कृतिसाध्यत्वम्? अत्र सन्देहाः सन्ति वा? अस्तु, पुनः तृतीयं नैयायिकाः एव वदन्ति। अत्र मीमांसकाः न सन्ति, मीमांसकाः अग्रे आगमिष्यन्ति। नैयायिकानामेव विषयः। सर्वादौ तैः कथ्यते कृतिसाध्यत्वम् इति वक्तव्यम् इति तैः कथ्यते। एवमेव बलवद् अनिष्ट अननुबन्धित्वम् इत्यर्थः अपि अत्र योजनीयः। इष्टसाधनत्वं प्लस कृतिसाध्यत्वं प्लस बलवत् अनिष्ट अननुबन्धित्वम्। अत्र त्रयः शब्दाः सन्ति। बलवत् अनिष्टम्, अनिष्टं नाम कः अर्थः? विघ्नः। अनिष्टम् इष्टम् अनिष्टम् इति न, अनिष्टशब्दस्य प्रकृते विघ्नाः इत्यर्थः। बलवत् विघ्नः, तस्य अभावः, विघ्नानाम् अभावः अपि अत्र प्रवर्तनात्वे योजनीयम्। बलवत् अनिष्ट अननुबन्धित्वम्। अननुबन्धित्वम् इत्यस्य कः अभिप्रायः इति चेत् इष्टोत्पत्ति नान्तरीयका दुःखापेक्षया अधिक दुःख अजनकत्वम्। सम्यक् अस्ति, पश्यन्तु। इष्टोत्पत्तिनान्तरीयक दुःख। इदानीम् अस्माभिः यत्किमपि कार्यं क्रियते, कार्यकरणार्थं तत्र प्रयत्नः विधेयः। प्रयत्नकरणावसरे, कार्यकरणावसरे अस्माभिः ईषद् दुःखम् अनुभूयते। इदानीम् आफीस् प्रति गम्यते, परन्तु तत्र गमनवेलायां परिश्रमः अस्माभिः क्रियते। तत्र किञ्चित् आयासः भवति, पुनः यदि आतपः भवति चेत् पिपासा भवति, तत्र ईषदिव दुःखं जायते। तथा भवति इति कृत्वा वयम् आफीस् प्रति न गच्छामः वा? अवश्यं गच्छामः एव। यदि कार्यं कुर्मश्चेत् तर्हि अस्माकं सैलरी आगच्छति, जीवननिर्वहणं भवति इत्येतदर्थं तच्च दुःखम् अस्माभिः सह्यते। इदानीं याने आगन्तव्यं, गृहात् आफीस् प्रति, आफीस् तः गृहं प्रति याने आगन्तव्यं। तत्र बहु रश् भवति, बहवः जनाः तत्र आगच्छन्ति, उपवेष्टुं स्थलमपि न भवति, अतः महता प्रयासेन आगन्तव्यम्। तर्हि वयं न आगच्छामः वा? अहं वर्क् फ्रम् होम् एव करोमि इति वदामः वा? यदि सः तत्र अधिकारी आह्वयति चेत् अस्माभिः अवश्यं गन्तव्यमेव भवति। भवन्तः वक्तुं शक्नुवन्ति आटो अस्ति, ऊबर् यानम् अस्ति, अतः तत्र गन्तुं शक्यते खलु इति वदन्ति, परन्तु सर्वेषां तथा गन्तुम् अवसरः न भवति। ये वर्गीयाः जनाः भवन्ति ते ऊबर् अथवा आटो यानेन गन्तुं नैव शक्नुवन्ति। अतः तैः बस् यानेनैव गन्तव्यं। तत्र क्लेशः अस्ति। अथापि तत्र गम्यते वा न वा? अवश्यं गम्यते। तदेव कथ्यते इष्टोत्पत्तिनान्तरीयक दुःख। कार्यकरणे किञ्चित् ईषदिव दुःखं जायते, परन्तु तच्च दुःखं सह्यं भवति। इष्टोत्पत्तौ नान्तरीयक दुःखापेक्षया, नान्तरीयकं यत् अवश्य सह्यं यत् दुःखं तदपेक्षया अधिक दुःखं न स्यात्। वयं यत्किमपि कार्यं कुर्मः तत्र ईषदिव क्लेशः भवति, दुःखं भवत्येव, परन्तु तत् सह्यं भवति। तादृश सह्य दुःखापेक्षया अधिक दुःखं तस्मिन् कार्ये न स्यात्। यदि अधिक दुःखं जनयति तत् कार्यं तर्हि वयं तादृशं कार्यं कर्तुमेव न गच्छामः। तदेव कथ्यते बलवत् अनिष्ट अननुबन्धित्वं। नान्तरीयकं यत् दुःखमस्ति तदपेक्षया अधिक दुःखं तेन कार्येण नैव जायेत।
तदानीमेव पुरुषस्य तस्मिन् कर्मणि प्रवृत्तिः भवति। यदि तत् कार्यम् एतादृश अधिकदुःखं जनयति तर्हि पुरुषस्य प्रवृत्तिः नैव जायते। अतः प्रवर्तनात्वम् इति लक्षणे बलवत् अनिष्ट अननुबन्धित्वम् इत्यपि अंशः योजनीयः। यदि एषः अंशः नैव योज्यते तर्हि का हानिः इति चेत् यदि एवं न स्वीक्रियते बलवत् अनिष्ट अननुबन्धित्वम् इति अंशः यदि न स्वीक्रियते तर्हि मधु विष संपृक्त अन्नभक्षणे नागलोकात् अमृतस्य आनयने प्रवृत्तिः स्यात् पुरुषस्य। इदानीं बहु बुभुक्षा तस्य जाता, सः अन्नं पश्यति, अन्नं पश्यति, यदि अन्नं खादति चेत् तस्य बुभुक्षा निवार्यते, परन्तु तद् अन्नं विषसम्पृक्तमस्ति, भोक्तुं रुचिकरं भवति। तत्र ललाटायां यदा संस्थापयामः, मुखे यदा संस्थापयामः तदा बहु रुचियुक्तं भवति, परन्तु यदि अन्तः गच्छति चेत् तर्हि अस्माकं मरणं निश्चयेन भवति। एवमेव नागलोकात् अमृतस्य आनयन, नागलोके अमृतं मिलति इति वयं जानीमः, परन्तु यदि तदर्थं नागलोकं प्रति गच्छामश्चेत् अमृतपात्रं तु उपरि भवति, तत्र नागाः भवन्ति। यदि वयं तत्र गच्छामश्चेत् नागाः किं कुर्वन्ति, अस्मात् भक्षयन्ति। अतः नागलोकगमनम् अपि कर्तुं न शक्यते। अमृतानयनम् इति सत्यमेव, परन्तु तत्र गमनमात्रेण नागाः दष्टाः, नागैः दष्टाः भवेम, ततः अस्माकं मरणं भवति। अतः अत्र नान्तरीयक दुःख अपेक्षया अधिक दुःखम् अत्र अस्ति इति हेतोः यस्य कस्यापि पुरुषस्य मधुविष संपृक्त अन्नभक्षणे प्रवृत्तिः न भवति, नागलोकात् अमृतस्य आनयनेपि प्रवृत्तिः न भवति। अतः किं वक्तव्यम्, इष्टसाधनत्वं कृतिसाध्यत्वं बलवदनिष्ट अननुबन्धित्वम् उभयं त्रीणि अपि अंशानि अत्र भवेयुः, अंशाः अत्र भवेयुः। यद्यपि मधुविष संपृक्त अन्नभक्षणे इष्टसाधनत्वम् अस्ति, यदि अहं भोजनं करोमि चेत् मम बुभुक्षा शान्ता भवति, किञ्च मत्कृति साध्य, तत्र पात्रे यद् अन्नम् अस्ति तत् भक्षणं कर्तुम् अहं शक्नोमि इत्यपि ज्ञानमस्ति, इष्टसाधनत्वज्ञानमपि अस्ति, कृतिसाध्यत्वज्ञानमपि अस्ति, परन्तु बलवत् अनिष्ट अननुबन्धित्वं नास्ति, अधिक दुःखाभावः अत्र नास्ति, अधिक दुःख एव अस्ति। यदि वयं तादृशम् अन्नं भक्षयामश्चेत् अस्माकम् अवश्यं मरणं जायते। अतः अस्मिन् कर्मणि बलवत् अनिष्ट अननुबन्धित्वं नास्ति इति हेतोः तस्मिन् कर्मणि वयं प्रवृत्ताः नैव भवेम। अतः बलवत् अनिष्ट अननुबन्धित्व ज्ञानस्यापि लिङ्गर्थः लिङ्गर्थे निवेशनीयः। यदि एवं स्वीक्रियते तर्हि विषसम्पृक्त मधुभोजने इदं भोजनं मदिष्टं मरणं साधयति, मद अनिष्टम्, इष्टं न, मत् अनिष्टम्, यदि अहं भोजनं करोमि चेत् अवश्यम् मम मृतिः जायते इति ज्ञानस्य सद्भावात् यस्य कस्यापि पुरुषस्य तत्र प्रवृत्तिः न भवति। अतः बलवदनिष्ट अननुबन्धित्वं विघ्नाभावः इत्यंशः अपि प्रवर्तनात्वे योजनीयः। इत्थञ्च इष्टसाधनत्वं कृतिसाध्यत्वं बलवदनिष्ट अननुबन्धित्वम् इति त्रीणि लक्षणानि प्रवर्तनात्वस्य। ततश्च प्रवर्तनायां लिङ्लकारः भवति इत्येवं वक्तव्यम् इति नैयायिकाः अभिप्रयन्ति। यद्यपि वैयाकरणैः केवलम् इष्टसाधनत्वम् इत्येव लक्षणम् उक्तं, परन्तु तत्र अवश्यं न्यूनता अस्ति। तत्र द्वयोः अंशयोः निवेशः करणीयः। एकं तु कृतिसाध्यत्वम् इत्यंशः योजनीयः, तेन सह बलवदनिष्ट अननुबन्धित्वम् इत्यपि अंशः योजनीयः।
एतादृश ज्ञाने सत्येव पुरुषस्य सर्वत्रापि कार्ये प्रवृत्तिः जायते। अतः इष्टसाधनत्वं कृतिसाध्यत्वं बलवदनिष्ठ अननुबन्धित्वं च प्रवर्तनात्वम् इति लक्षणं वक्तव्यम् इति नैयायिकैः कथ्यते। किमिदं लक्षणं वैयाकरणैः अङ्गीक्रियते वा? वैयाकरणैः केवलम् एक एव अंशः उक्तः, नैयायिकैः अपूर्व अंशद्वयमुक्तम्। एतदंशद्वयं वैयाकरणैः स्वीक्रियते वा? तर्हि तैः तस्मिन् लक्षणे परिष्कारः क्रियते वा इति चेत् नास्ति। वैयाकरणैः इदं मतं नैव स्वीक्रियते। तर्हि कृतिसाध्यत्वम् इत्यर्थः कथं सिद्ध्यति? वैयाकरणानां मते बलवदनिष्ठ अननुबन्धित्वम् इत्यर्थः वैयाकरणानां मते कथं सिद्ध्यति इति चेत् मार्गान्तरं वैयाकरणैः कथ्यते। कः मार्गः? तन्मतखण्डनं। नैयायिकैः यत् अंशद्वयम् उक्तं तद् अंशद्वयम् अनपेक्षितम् इति वैयाकरणैः कथ्यते। तत्र प्रथमः अंशः नैयायिकैः उक्तः कृतिसाध्यत्वम्। इदं कार्यं मत्कृतिसाध्यम्, अतः कृतिसाध्यत्वम् इति अंशः योजनीयः इति नैयायिकैः उक्तम्। परन्तु कृतिसाध्यत्वम् इत्यंशः अत्र अनपेक्षितः। तर्हि सः अर्थः कथं सिद्ध्यति? यदि प्रवर्तनात्वम् इति लक्षणे सः अंशः नैव योजितः तर्हि सः अर्थः कथं सिद्ध्यति इति चेत् तदर्थस्य लोकत एव लाभात्। लोकत एव लाभः इत्यस्य कः अभिप्रायः इति चेत् इदं कार्यं मम प्रयत्न साध्यं वा न वा इति ज्ञानं जायते। परन्तु कथं जायते इति चेत् अनुमान प्रमाणेन जायते अथवा व्यवहारादिना जायते। व्यवहारः तथा अस्ति। वयं यत्किमपि कार्यं कुर्मः, इदं मम प्रयत्न साध्यं वा न वा इति सपरेट्ली वयम् उपविश्य नैव चिन्तयामः। तद् सर्वं मनसि निधायैव अस्माभिः तस्मिन् कार्ये प्रवृत्तिः क्रियते। अतः एतदर्थं पुनः लिङ्लकारः वक्तव्यः इति अपेक्षा नास्ति। व्यवहारादिना एव सः अर्थः सिद्ध्यति, यद्वा अनुमान प्रमाणेन। अस्माकं सकाशे चत्वारि प्रमाणानि सन्ति। प्रत्यक्ष, अनुमान, उपमान, शब्द इति चत्वारि प्रमाणानि सन्ति। तत्र कृतिसाध्यत्वम् इति यः अंशः अस्ति स च अंशः अनुमान प्रमाणेन सिद्ध्यति। कथम् अनुमान प्रयोगः इति चेत् इदं कार्यं मम प्रयत्न साध्यं, मत् कृति साध्य तन्नाम मम प्रयत्न साध्य विरोध्यंशस्य अभावात्। इदानीं मया MA पठ्यते, MA पदव्यर्थं मया आवेदनं कृतं, कक्षाः अपि इदानीं कक्षां प्रत्यपि अहम् अटेण्ड् करोमि, इतः परं परीक्षामपि लिखामि। अत्र विरोधाः किमपि सन्ति वा, विरोधांशाः सन्ति वा न वा इति अस्माभिः विचार्यैव इदानीम् अस्माभिः कक्षायाम् उपविश्य पाठः श्रूयते। यदि विरोधाः भवन्ति चेत् वयम् एतदर्थं प्रवृत्ताः एव न भवेम। सर्वं भवद्भिः पूर्वमेव निश्चयः कृतः खलु, अहं कर्तुं शक्नोमि वा, मम अवगमनं भवति वा इति एतत् सर्वं मनसि निधायैव अनन्तरमेव भवद्भिः कार्ये प्रवृत्तम्। इत्थञ्च कार्यप्रवृत्तौ कृतिसाध्यत्वं पूर्वमेव अस्माभिः निश्चयः क्रियते अनुमानप्रमाणेन। यदि अहम् इदानीं परीक्षां लिखामि, पाठं शृणोमि चेत् किमपि अत्र कष्टसाध्यं किमपि अस्ति वा, अथवा मम किमपि अत्र क्लेशाः भवन्ति वा, गृहे ये केऽपि तर्जयन्ति वा, कुतः ये इदानीं पठन्ति अस्ति इति केऽपि वदन्ति वा इति सर्वं वयं विचिन्तयामः। तत्सर्वं विचिन्त्यैव अस्माभिः तस्मिन् कर्मणि प्रवृत्ताः भवेम, अस्माभिः प्रवृत्तिः क्रियते। इत्थञ्च इदं कर्म अथवा इदं कार्यं मम प्रयत्न साध्यं वा न वा इति विचारः अनुमान प्रमाणेनैव सिद्ध्यति।
अथवा व्यवहारादिना वा सिद्ध्यति तदर्थं वक्तुं लिङ्लकारः अनपेक्षित एव अस्माकं सकाशे कश्चन न्यायः अस्ति अनन्यलभ्यो हि शब्दार्थः प्रायः धात्वर्थप्रकरणे आगतं स्यात् न आगतमेव अनन्यलभ्यो हि शब्दार्थः कः अभिप्रायः अनन्यलभ्यः शब्दार्थः इत्यस्य आगतं खलु तिङ् प्रत्ययानाम् अर्थः कः इति विचारावसरे अनन्यलभ्यो हि शब्दार्थः इति न्यायः आगतः कः अभिप्रायः न स्मरन्ति वा शब्दार्थः यत् सम्बन्धः अस्ति तद् अनन्य इति वा संक्षेपेण उच्यते अनन्यलभ्यो हि शब्दार्थः कः अभिप्रायः अनन्यलभ्यः शब्दार्थः न जानन्ति इदानीम् अस्माभिः सर्वस्यापि शब्दस्य अर्थः कः इति विचारः क्रियते इदानीं धातोः अर्थः कः तिङ् प्रत्ययस्य अर्थः कः इति विचारः क्रियते तत्र धातोः एषः अर्थः तिङ् प्रत्ययस्य एषः अर्थः इति डिसैड् क्रियते निर्धारः क्रियते तत्र सः अर्थः अन्येन शब्देन उपलब्धः नैव स्यात् इदानीं धातोः फलं व्यापारः धात्वर्थः इति अस्माभिः तत्र निश्चयः क्रियते सिद्धान्तः उपस्थाप्यते परन्तु फलं पुनः व्यापारः इति यौ अर्थौ स्तः तौ अर्थौ अन्येन शब्देन बोधितौ न स्याताम् तदानीमेव धातोः तौ अर्थौ इति वक्तुं शक्यते यदि स च अर्थः अन्येन लभ्यते अन्येन केनचित् शब्देन प्रत्ययेन अथवा प्रातिपदिकेन वा सः अर्थः लभ्यते तर्हि सः अर्थः धात्वर्थः भवितुं नार्हति इदानीं धातोः व्यापारार्थः इति कथ्यते यदि सः व्यापारः तिङ् प्रत्ययस्य अर्थः अथवा प्रातिपदिकस्य अर्थः इति यदि वयं स्वीकुर्मः तर्हि सः व्यापारः धातोः अर्थः भवितुं नार्हति अनन्यलभ्यः हि शब्दार्थः अन्येन प्रमाणेन अथवा अन्येन शब्देन यः अर्थः न लभ्यते स एव तस्य शब्दस्य अर्थः इदानीम् अस्माभिः लिङ्लकारस्य अर्थः कः इति विचारः क्रियते लिङ्लकारस्य प्रवर्तनात्वम् इत्यर्थः इति अस्माभिः पूर्वम् उपपादितम् इदानीं नैयायिकैः किमुक्तं कृतिसाध्यत्वमपि लिङ्लकारस्य अर्थः इति नैयायिकैः उक्तम् तस्य खण्डनवेलायाम् अस्माभिः कथितं कृतिसाध्यत्वम् इति अर्थः अनुमानप्रमाणेन लभ्यते अथवा व्यवहारादिना लभ्यते इति अस्माभिः कथ्यते तर्हि कृतिसाध्यत्वम् इति अर्थः अन्येन नाम अनुमानप्रमाणेन व्यवहारादिना वा लभ्यते अतः सः कृतिसाध्यत्वरूपः अर्थः लिङर्थः भवितुं नार्हति प्रवर्तनारूप अर्थः येन केनापि नैव मिलति अनुमानप्रमाणेनापि नैव साध्यते व्यवहारादिनापि नैव साध्यते अन्यस्य कस्यापि शब्दस्य प्रवर्तनारूपार्थः नास्ति अतः अनन्यलभ्यः यः प्रवर्तनारूपार्थः स एव लिङ्लकारस्य अर्थः भवति अतः अनन्यलभ्यो हि शब्दार्थः इति न्यायेन कृतिसाध्यत्वरूपः अर्थः लिङ्लकारस्य वक्तुं न शक्यते यतोहि स च अर्थः अन्येन साध्यते अनुमानप्रमाणेन सः अर्थः साध्यते व्यवहारादिना वा सः अर्थः साध्यते अन्येन सः लभ्यते अतः सः न लिङ्लकारस्य अर्थः भवितुम् अर्हति किन्तु लिङ्लकारस्य प्रवर्तना इत्येव अर्थः प्रवर्तना नाम इष्टसाधनत्वम्
अतः इष्टसाधनत्वमेव लिङ्गर्थः न कृतिसाध्यत्वम्। तदेव ग्रन्थकारः कथयति। कृतिसाध्यत्वरूपः अर्थः अनुमानादिना, अनुमानादिना नाम अन्येन, अन्येन लभ्यत इत्यतः सः लिङ्गः शक्यः न। शक्तं शक्यः शक्यता इति तत्र अंशत्रयम्। शक्तं नाम पदं, शक्यः नाम अर्थः। अत्र किं पदम्? अत्र लिङ् इति पदम्। अतः लिङ् इति पदं शक्यं भवति, तस्य अर्थः शक्यः। तर्हि सः अर्थः कः? प्रवर्तनारूपः अर्थः। लिङ् इति पदस्य अर्थः शक्यः इस् इक्वल् टु अर्थः। लिङ् इति पदस्य शक्यः प्रवर्तनारूपः, न तु लिङ् इति पदस्य कृतिसाध्यत्वम् इति शक्यः भवितुम् अर्हति। शक्यः इस् इक्वल् टु अर्थः। अतः लिङ्लकारस्य प्रवर्तना इत्येव शक्यः, न तु कृतिसाध्यत्वम् इति शक्यः भवितुम् अर्हति। अतः अत्र इष्टसाधनत्वमेव प्रवर्तनात्वं। प्रवर्तनात्वं लिङ्गः अर्थः, प्रवर्तनात्वं नाम इष्टसाधनत्वम्। अतः कृतिसाध्यत्वं लिङ्गर्थः अथवा कृतिसाध्यत्वं प्रवर्तनात्वम् इति तु वक्तुं न शक्यते इति वैयाकरणैः कथितम्। यतोहि कृतिसाध्यत्वमित्यर्थः अनुमानप्रमाणेनैव सिद्ध्यति। अतः अस्माभिः कृतिसाध्यत्वम् इति अंशः लक्षणे नैव उक्तः। केवलम् इष्टसाधनत्वमेव प्रवर्तनात्वम् इति अस्माभिः उपपादितम्। अतः अत्र न्यूनता नास्ति इति वैयाकरणैः कथ्यते। पुनः द्वितीयः अंशः अपि खण्ड्यते, बलवत् अनिष्ट अननुबन्धित्वम्। एषः अपि अंशः अनपेक्षितः। एषः अपि अंशः अत्र प्रकृते अनपेक्षितः, सोऽपि अंशः अन्यथा सिद्ध्यति। तत् कथम् इति पुनः अग्रे उच्यते। इत्थञ्च प्रवर्तनात्वम्, इष्टसाधनत्वमेव प्रवर्तनात्वम् इति वैयाकरणमतरीत्या प्रवर्तनात्वस्य लक्षणं। तत्र नैयायिकैः कृतिसाध्यत्वम् इति अंशः योजनीयः इति तत्र आक्षेपः कृतः। तद्वदेव बलवदनिष्ट अननुबन्धित्वम् इत्यर्थः अपि निवेशनीयः इति नैयायिकैः उक्तं। तत्र सर्वादौ कृतिसाध्यत्वम् इति अंशः अनपेक्षितः इति वैयाकरणैः खण्ड्यते। कुतः अनपेक्षितः इति चेत् कृतिसाध्यत्वम् इति अर्थः अनुमानप्रमाणेन व्यवहारादिना वा सिद्ध्यति। अतः अन्येन सह लभ्यते, अन्येन अनुमानप्रमाणेन स च अर्थः लभ्यत इति हेतोः अनन्यलभ्यो हि शब्दार्थः इति न्यायेन केवलं प्रवर्तनारूपः अर्थः एव लिङ्लकारस्य अर्थः भवितुम् अर्हति, न अन्ये अर्थाः इति एकः अंशः खण्डितः। द्वितीयः अंशः अपि खण्ड्यते। खण्डनरीतिः पुनः अग्रे कथ्यते। अत्र संशयाः सन्ति वा? महोदय, अत्र भवती शक्यः शक्यं शक्तम् इति पदत्रयम् उक्तमस्ति। अत्र शक्यः इति अर्थः इति तत्सर्वम् आगतं खलु? भूषणेन आगतं वा? शक्तं पदम् इति शक्यं किं? शक्यः अर्थः। अत्र केवलं पदद्वयं वा? शक्यः शक्तम् इत्येव वा? शक्तं शक्यः, पुनः किमस्ति? शक्यता। शक्ये अर्थे विद्यमानः धर्मः शक्यता। तत्र भूषणे वर्णितं खलु? तत्र लिङ्गर्थ विचारं मया पूर्वं पाठितम्, अतः स्मृतम्। इदानीं धात्वर्थप्रकरणमपि अध्ययनं क्रियते खलु? नागतं वा? शक्यः, शक्तं, शक्यः, शक्यता इति त्रीणि पदानि। न श्रुतं वा? श्रुतं, परन्तु तत्र इतोपि स्पष्टीकरणार्थं पृष्टमस्ति। स्पष्टीकरणार्थम् इदानीं मया पुनः द्रष्टव्यं। मया कदाचित् गत सेमिस्टर् मध्ये पाठितम्, अतः स्मृतं। कुत्र अस्ति इति अहं न स्मरामि। तत्र त्रीणि पदानि आगच्छन्ति। शक्तं, शक्यः, पुनः शक्यता। शक्तम् इस् इक्वल् टु पदं, शक्यः इस् इक्वल् धर्मः
इदानीं घटम् इति यत् पदम् अस्ति तत् शक्तम् तत्र कम्बुग्रीवादिमत् अर्थः शक्यः तत्र विद्यमानः धर्मः शक्यता घटत्वम् इति शक्यता पुनः अग्रे मा पृच्छन्तु अहम् एतावदेव जानामि अवच्छेदकशक्तिविषये आयाति एतत् किं किम् अवच्छेदकशक्तिविषये अवच्छेदक अवच्छेद अहं न्यायशास्त्रम् अधिकं न जानामि एतावत् मया शक्तं शक्यः शक्यता शक्तं पदं शक्यः अर्थः शक्यता नाम तत्र विद्यमानः धर्मः त्रीणि पदानि अत्र किं शक्यः न इति कथ्यते तत्र किमुक्तं ग्रन्थकारेण कृतिसाध्यत्वम् इति एकवारम् अत्र काचित् पङ्क्तिः अस्ति कृतिसाध्यत्वं तथापि यागादौ सर्वत्र तल्लोकत एव लभ्यत इति अनन्यलभ्यत्वात् न तत् शक्यम् इति ग्रन्थकारेण कथितम् कृतिसाध्यत्वम् इति अर्थः यद्यपि अस्ति परन्तु यागादिकर्मसु यागादि नाम वैदिककर्मसु अथवा लौकिककर्मसु सर्वत्रापि तत् नाम कृतिसाध्यत्वम् इति अर्थः लोकत एव लभ्यते लोकतः इत्यस्य अर्थद्वय अनुमानप्रमाणेन व्यवहारादिना वा इति लोकत एव लभ्यत इति अनन्यलभ्यत्वात् अतः कृतिसाध्यत्वम् इति अर्थः अन्येन प्रमाणेन अनुमानादि प्रमाणेन लभ्यत इति हेतोः न तत् शक्यं सर्वनाम प्रयोगः अस्ति न निषेधः तत् नाम लिङ् लकारः तत् शक्यं लिङ् लकारस्य शक्यः एषः न भवति लिङ् लकारः शक्तं भवति शक्तस्य लिङ् लकारस्य शक्यः अर्थः भवितुं नार्हति कृतिसाध्यत्वम् इति अर्थः इति अत्र समन्वयः कर्तव्यः न तत् शक्यं लिङ् लकारस्य शक्तस्य शक्यः अर्थः भवितुं नार्हति कृतिसाध्यत्वम् इति अर्थः तत् इदानीं नूतनतया श्रूयते खलु तत्र पङ्क्तयः पुनः पुनः द्रष्टव्याः तदानीं सर्वत्रापि सर्वनामप्रयोगः एव भवति तत् एतत् तस्य एतस्य कस्य नाम कस्य सर्वनाम्नः पूर्वपरामर्शः अतः पूर्वपरामर्शं कृत्वा पुनः कथम् अर्थः इति ज्ञेयः अन्यथा तत्र तत्शब्दस्य सर्वनामशब्दस्य अर्थः एव न ज्ञायते एषः बहु अधिकं न किं सर्वनामशब्दानाम् अधिकः उपयोगः अत्र न दृश्यते परन्तु शेखरादिग्रन्थे तावत् केवलं सर्वनामशब्दाः एव तस्य एतस्य तस्य खण्डनम् अस्य खण्डनम् इत्येव कथयति तस्य नाम कस्य इति तु न ज्ञायते इदानीं पृष्ठस्य आदिभागे किमपि कथयति सूत्रं कथयति पुनः द्वितीयपृष्ठे वा तृतीयपृष्ठे वा तस्य इति कथयति तं सूत्रं मनसि निधाय अस्माभिः व्याख्यानं पठित्वा तस्य इति शब्देन कः गृह्यते इति पुनः तत्र द्रष्टव्यः भवति अतः सर्वनामशब्दस्य अर्थः कः इति ज्ञानमेव तत्र चालेञ्ज् भविष्यति अस्तु एतत् पठन्तु वारं वारं यतोहि अत्र लकारार्थप्रकरणे अन्येषु लकारेषु चिन्ता नास्ति सम्यक् ज्ञायते केवलं लिट् लकारस्य विषये तत्र विषयः अस्ति पुनः लिङ् लकारस्य विषये लिङ् लकारविषये तत्र किञ्चित् काठिन्यम् अस्ति अन्यत् सर्वम् अस्माकं ज्ञायते लट् पुनः लोट् लृट् इत्यत्र कोऽपि विशेषाः एव न सन्ति केवलं लिट् लकारे लिङ् लकारे यतोहि इमानि पदानि नूतनानि केवलं भवतामेव न अस्माकमपि इदं मदिष्टसाधनम् एतत् सर्वं प्रायः मीमांसाशास्त्रे आगच्छति अतः सर्वाणि अपि पदानि नूतनानि परन्तु अर्थस्तु ज्ञायते एव स च अर्थः नूतनैः पदैः तत्र विन्यस्यते तावत् अतः एकवारं पदं सम्यक् पठन्तु अर्थमपि पश्यन्तु यदि न ज्ञायते पुनः अग्रे कथ्यते महोदय इदानीं वैयाकरणानां न्याय तदेव उक्तवती किल मीमांसकानां न अत्र मीमांसकाः नागतः ओके ओके मीमांसकाः अन्ते आगच्छन्ति मीमांसकाः अत्र अस्माकम् अनुकूलमेव जनयन्ति ओके
इदानीं नैयायिकानां व्याकरणानां नैयायिकाः एव आगताः ते खण्डिताः इतोपि एकः अंशः खण्डनीयः तत् अग्रे ओके धन्यवादः। अस्तु।